कल्याणार्बुदगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनायकाय श्रीनिवासाय मङ्गलम्। ओम श्रीं अस्मिन् कलशे ओम भूः महाविष्णुमावाहयामि ओम भुवः विष्णुमापूजयामि। हरः ओम हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावहां महावह जातवेदो लक्ष्मीमनवगामिने यस्यां हिरण्यं विन्देयं गावश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां स्थितं पद्मवर्णं तामिवोपक्वये श्रियम् चन्द्रां प्रवासां यशसा ज्वलन्ते श्रियं लोके देवी तिष्ठामुदारां तां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीरेण शतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतितवृक्षोतबिल्वः तस्य फलानि तपसोऽनुदन्तो मायान्तरायाश्च बाक्याः लक्ष्मीः तुमां देवः सकः कीर्तिश्च मणिनः सह।